अकाल मृत्यु से बचाने वाले महाकाल के इस महामंत्र उच्चारण पाठ को अपने जीवन में एक बार सुनकर छोड़ दें। भक्तों, यमराज भी आपका रक्षक बन जाएंगे, क्योंकि कालों के काल महाकाल का ये बहुत ही प्रभावशाली महामंत्र है। भगवान शिव के इस महामंत्र उच्चारण पाठ को श्रवण करने से पहले महाकाल के इस छोटी सी कथा के माध्यम से इस मंत्र के प्रभाव को समझ लेते हैं। पौराणिक कथाओं के अनुसार उज्जैन में एक शिव भक्त ब्राह्मण निवास करते थे। यहाँ पर रहने वाले लोग दूषण नाम के राक्षस के प्रकोप से डरते थे। लोग उस राक्षस को काल के नाम से जानते थे। ब्रह्मा जी से दूषण को कई शक्तियां मिली थीं, जिन शक्तियों का दुरुपयोग कर वह निर्दोष लोगों को परेशान करता था। राक्षस की शक्तियों के प्रकोप से ब्राह्मण काफी दुखी रहता था। एक दिन ब्राह्मण ने भगवान शिव से राक्षस को नाश करने की प्रार्थना की, लेकिन भगवान शिवजी ने काफी वक्त तक कुछ नहीं किया। प्रार्थनाओं का असर न होता देख एक दिन ब्राह्मण कई घंटों तक भगवान शिव की पूजा में लीन होकर तपस्या करते हुए शिवजी से विनती करने लगा। अपने ब्राह्मण भक्त की तपस्या को देखकर भगवान शिव हुंकार के रूप में प्रकट हुए और दूषण का वध कर दिया। क्योंकि लोग दूषण को काल कहते थे, इसलिए उसके वध के कारण भगवान शिव का नाम महाकाल पड़ा। शास्त्रों के अनुसार तब से आज तक जो भी भक्त भगवान शिव जी के हुंकार रूप का ध्यान करके इस महामंत्र का नित्य दिन एक माला जाप करते हैं या महामंत्र उच्चारण पाठ को श्रवण करते हैं, उनके जीवन की रक्षा खुद महाकाल करते हैं। अगर किसी व्यक्ति के कुंडली में ग्रहों की दशा खराब स्थिति में है, हाथ की जीवन रेखाएं छोटी हैं, हमेशा मृत्यु का भय सताता रहता है, तो सबसे पहले वैसे लोगों को सतर्क रहना जरूरी है भक्तों। क्योंकि शास्त्रों में यह भी बताया गया है कि सचेत चले तो काल न खाए। अगर आप अपने जीवन में रक्षा प्राप्त होने की कामना करते हैं तो महाकाल का ये महामंत्र बहुत ही लाभकारी साबित होगा। क्योंकि अकाल मृत्यु से बचाने वाले महाकाल के इस महामंत्र के प्रभाव से यमराज भी रक्षक बन जाते हैं। महामंत्र उच्चारण पाठ को श्रवण करते समय भगवान शिव जी यानी महाकाल का ध्यान करते हुए अपने जीवन को रक्षा प्रदान करने और लंबी आयु का वरदान देने की विनती महाकाल से करते हुए संख्या के अनुसार महामंत्र उच्चारण पाठ को पूरा 108 बार सुने। महाकाल आपको लंबी आयु का वरदान शीघ्र प्रदान करेंगे। भक्तों, महामंत्र उच्चारण पाठ को सच्ची श्रद्धा भाव से श्रवण करें। अवंतिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानंद रूपाय महाकालाय ते नमः। अवंतिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानंद रूपाय महाकालाय ते नमः। अवंतिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानंद रूपाय महाकालाय ते नमः। अवंतिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानंद रूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम्
मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम्
मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम्
मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम्
मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः। सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः।
अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अवन्तिकायां विहितावतारम् मुक्ति प्रदानाय च सज्जनानाम् अकाल मृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम्। हुं हुं कारणमस्तुभ्यं निष्कलाय नमो नमः सच्चिदानन्दरूपाय महाकालाय ते नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य के साथ सही कर्म करते हुए महाकाल पर भरोसा रखें। महाकाल आपकी रक्षा सदैव करेंगे भक्तों।